येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति च नैपुण्ये महर्षयः तोष्टुम्यमारुक्तगणानुविजयतेतरा। मुन्वलौ क्रियायां क्रियार्थायां इति सूत्रस्य विवरणं चलति। तत्र सूत्रार्थः उक्तः मुन्वलौ क्रियायां क्रियार्थायाम् इत्यस्य क्रियार्थायां क्रियायाम् उपपते भविष्यत्यर्थे धातोः एतौ स्तः। मान्दत्वात् अव्ययत्वं कृष्णं द्रष्टुं याति कृष्णं दर्शको याति इति उदाहरणद्वयमपि अस्माभिः प्रतिपादितम्। अत्र भविष्यत्यर्थे धातोः एतौ स्तः इति उक्तम्। कृष्णं दर्शकः याति इति पर्यन्तम् अस्माकं विवरणं सम्पन्नम्। अत्र एकः विषयः चर्चितः अस्ति। तत्र भवन्तः जानन्ति यदा कृतन्तप्रकरणस्य आरम्भसमये वयं धातोः इति सूत्रानन्तरम् एकं सूत्रम् अस्माभिः पठितमस्ति। वा असरूपो अस्त्रियाम् इति एकं सूत्रम् अस्माभिः पठितमस्ति। वासरूपो अस्त्रियाम् इति अस्ति सूत्रम्। अर्थात् तत्र एवमस्ति, यत्र धात्वधिकारे तत्र किं भवति, अहं सूत्रं दर्शयामि। धात्वधिकारे तत्र एकक्षणं, वासरूपो स्त्रियाम् इति सूत्रं। तत्र किञ्चित् विवरणं करिष्यामि अहं, कारणं ये नवीनाः सन्ति ते जानन्तु इति कृत्वा ईषद्मात्रं विवरणं करिष्यामि। यदा सामान्यतः सर्वत्र शास्त्रे सामान्यविधयः अपि भवन्ति, अपवादविधयः अपि भवन्ति। सामान्यप्रत्ययाः अपि भवन्ति, अपवादप्रत्ययाः भवन्ति। यत्र अपवादप्रत्ययः भवति तर्हि सामान्यप्रत्ययस्य नित्यबाधः भवति, सामान्यप्रत्ययस्य नित्यबाधः भवति। यदा अपवादस्य बलमस्ति, अपवादबलीयसि इति नियमः, तदनुसारम् अपवादप्रत्ययः एव अथवा अपवादनियमः एव प्रवर्तते, सामान्यस्य बाधः भवति तेन। परन्तु अस्मिन् प्रकरणे तथा नास्ति। अस्मिन् प्रकरणे धात्वधिकारे किं भवति, यदि प्रत्ययः भवति सः प्रत्ययः यदि समानरूपः नास्ति, असमानरूपः भवति। समानरूपः असमानरूपः इति भेदद्वयम्। अर्थात् कदाचित् अनुबन्धलोपानन्तरं यदा यदा तत्र सर्वेषु प्रत्ययेषु अनुबन्धाः भवन्ति, तर्हि अनुबन्धानां लोपानन्तरं यद् अवशिष्यते तत्र यदि समानरूपता अस्ति तर्हि भिन्नः विषयः। यदि असमानः भवति चेत्, असमानः इत्युक्ते अनुबन्धलोपानन्तरं प्रत्ययौ यदि असमानौ अर्थात् एकविधं नास्ति, भिन्नभिन्नस्वरूपस्य भवति, भिन्नभिन्न आनुपूर्वी भवति, आनुपूर्वी इति स्पेल्लिङ्ग्, भिन्नभिन्न आनुपूर्वी भवति, तर्हि तत्र नित्यबाधा न भवति, तत्र वैकल्पिकबाधा भवति इति नियमः। अर्थात् सामान्यप्रत्ययस्य अपवादप्रत्ययेन विकल्पेन बाधा भवति इत्यर्थः, वैकल्पिकः नियमः। तत् कुत्र, यदि तत्र कृत्प्रत्ययः असमानः भवति चेत्, समानः भवति चेत् नित्यबाधा, असमानबाधा भवति, असमानः अस्ति चेत् विकल्पेन बाधा भवति इति नियमः। नित्य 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 बाधा न भवति इत्यर्थः, यदि असमानप्रत्ययः अस्ति। तर्हि समानता असमानता च एतत् सर्वं मया विस्तरेण पूर्वं प्रतिपादितं। भवन्तः मम कृतन्तप्रकरणस्य तत्
वीडियो अस्ति यूट्यूब् मध्ये, भवन्तः तद् द्रष्टुं शक्नुवन्ति। आरम्भदिवसस्य दिनद्वयस्य वा तद् दृश्यते चेत् ततः द्रष्टुं शक्यते, ततः पठितुं शक्यते। तत्र अहं पूर्णं विवरणं कृतवान् अस्मि। तर्हि भासरूपो इति सूत्रस्य विवरणं कृतवान् अस्मि। तर्हि तत्र एवमस्ति, असरूपः प्रत्ययः भवति चेत् नित्यबाधः भवति इति अस्ति। इति एकः विषयः अस्माभिः अत्र स्मर्तव्यः। तदनन्तरं तत्र किमर्थं स्मर्तव्यम् इति अहं वदामि। अत्र इदानीम् एकः विषयः चर्चितः अस्ति। यदा यत्र नुल् प्रत्ययः विधीयते तत्र नुल् तस्मिन्नेव अर्थे नुल् तेन सह तृच् प्रत्ययः अपि नुल् तृचौ इति सूत्रे विहितमस्ति। तर्हि एकः प्रश्नः अत्र, नुल् भवति चेत् नुल् द्वारा किं भवति? नुल् द्वारा तृच् प्रत्ययस्य अपि तत्र बाधा भवति। इत्युक्ते पक्षे तृच् प्रत्ययः अपि तत्र भवितुम् अर्हति खलु इति एकः प्रश्नः। कारणं नुल् तृचौ इति अस्ति, नुल् अस्ति तृच् अस्ति, समानमस्ति तत्र। तर्हि नुल् भवति चेत् तृच् अपि भवितुम् अस्ति खलु, अर्हति खलु इति। तत्र असमानता अपि अस्ति। तत्र नुल् इत्यस्य वु इति अवशिष्यते, तृच् इत्यस्य तृ इति अवशिष्यते। तर्हि तत्र समानरूपता नास्ति, असमानरूपता अस्ति। तर्हि तत्र नुल् इत्यनेन तत्र विकल्पेन बाधा भवति चेत् तत्र उभयमपि भवितुम् अर्हति खलु इति एकः प्रश्नः उपस्थापितः। तदेव तत्र तस्य कारणं प्रश्नस्य एवमस्ति, वासरूपविधिः अस्ति इति कृत्वा। अर्थात् तत्र पश्यतु, अस्मिन् धात्वधिकारे असमानरूपः प्रत्ययः अपवादः वा बाधको भवति तृतिकारविहितप्रत्ययं वर्जयित्वा। स्त्रियां तिन् इत्यादि सूत्रेषु अयं नियमः नास्ति। भिन्नः विषयः, तत् पार्श्वे स्थापयति। तत्र नुल् तृचौ इति अस्ति। तर्हि नुल् तृचौ इत्यत्र नुल् इति उक्तं चेत् तृच् अपि भवितुम् अर्हति खलु इति प्रश्नः अस्ति। तत्र एवमस्ति, तत्र तस्य उत्तरं वदति, तस्य एवमस्ति, अर्थात् तत्र अत्र अस्मिन् प्रकरणे वासरूपविधि न भवति इति आचार्यस्य मतम्। अस्मिन् सन्दर्भे वासरूपेण तृजादयो न इति वदति। वासरूपप्रत्ययः इत्युक्ते वासरूपविधि इत्युक्ते विकल्पविधि, सामान्यप्रत्यय, असरूपेण अपवादेन सामान्यस्य पूर्णरूपेण नित्यबाधा नास्ति, विकल्पबाधा अस्ति, विकल्पेन बाधा भवति इति नियमः अस्मिन् सन्दर्भे न प्रवर्तते इत्यर्थः। वासरूपविधिना वासरूपेण तृजादयो न इति आचार्यः वदति। अत्र तृचादिप्रत्ययाः वैकल्पिकप्रत्ययाः अपवादप्रत्ययाः विकल्पेन न भवन्ति इति आचार्यस्य मतम्। किमर्थं न भवन्ति? अत्र वासरूपेण तृजादयः किमर्थं न भवति इति चेत् तत्र आचार्यः वदति, यदि तथा करणीयमासीत् तर्हि नुल् तृचौ इति ततः तत्र नुल् इति अनुवर्तनं कर्तुं शक्यमासीत् इति आचार्यस्य मतम्। यदा तत्र पुनः एकवारम् उक्त्वा, कुत्र नुल् तृचौ इति सूत्रे नुल् इति पुनः एकवारम् उक्त्वा आचार्यः अत्र अस्मिन् सूत्रे तुमुन्वलौ क्रियायां क्रियार्थायाम् इति सूत्रे पुनः नुल् इति कृतवान्। एकवारं तत्र कृत्वा पुनः द्वितीयवारम् अस्मिन् सूत्रे नुल् इति विधानम् एतस्य ज्ञापकं भवति। अस्मिन् सन्दर्भे तृच् प्रत्यय तृचादयः न भवन्ति इत्यस्य ज्ञापकमस्ति तद् इति तत्र विवरणमस्ति। तदेव पश्यतु, तत्र वाक्यं किं वाक्यमस्ति इदानीम्? अत्र वासरूपेण तृजादयो न, अर्थात् वा असरूप, तत्र तत्सूत्रमस्ति खलु, तत्र वासरूपविधिः अस्ति खलु, तेन वासरूपविधि द्वारा एतेन वासरूपो स्त्रियाम् इति सूत्रेण यद् अपवादनियमानां विकल्पविधि इति विषयः अत्र नास्ति। अत्र वासरूपेण इति तृजादयः न। तर्हि तस्य प्रमाणं किं? तत् किमर्थं न, कथं न इति चेत् तस्य उत्तरमस्ति, पुनः
न्वलुक्तेः पुनः न्वलुक्तेः इति अर्थात आचार्यः न्वल्तृचौ इति सूत्रं ते तस्मिन् सूत्रे न्वल् इति उक्त्वा तत् पुनः तुमुन्वलौ क्रियायां क्रियार्थायाम् इति सूत्रे न्वल् इति प्रत्ययस्य पुनरुच्चारणं तत्र ज्ञापकम् अत्र वासरूपविधिः न प्रवर्तते इत्यस्य प्रमाणम् इति तस्य आशयः। इति आचार्यः सामान्यरूपेण तद् विवरणं कृतवान्। तत्र पुनः तत्र त्रिजातयः इति उक्तं। त्रिजातयः इत्युक्ते तत्र कोऽपि वा अपवादप्रत्ययः अत्र न भवति। किमर्थं न भवति? तदेव त्रिजातयः इति आदिशब्दस्य योगं कृतवान्। अन्येपि प्रत्ययाः न भवन्ति, केवलं त्रिच् न, अन्येपि अपवादप्रत्ययः कोऽपि अत्र न भवति। यदा नन्दिग्रहि पचादिभ्यो लुणिन्यचः इत्यादि ये प्रत्ययाः विहिताः अपवादरूपेण तेषु एकोऽपि प्रत्ययः अत्र न भवति इति आचार्यः त्रिजातयो इति आदिशब्देन तत्र आचार्यः कथयितुम् इच्छति। केवलं त्रिच् इति न, त्रिजातयः त्रिजातयः अन्येपि प्रत्ययाः अपवादप्रत्ययाः भवन्ति, तेषु एकोऽपि प्रत्ययः अत्र अस्मिन् अर्थे न भवति इति आशयः आचार्यस्य। अत्र वासरूपेण त्रिजातयो न पुनर्न्वलुक्तेः इति तत्र सूत्रस्य विवरणम्। एतावदुक्त्वा एतावदेव तत्र विवरणमस्ति। एतद् विवरणं किञ्चित् अवशिष्टमासीत्, तदनन्तरं वयम् इदानीम् अग्रे गच्छामः। अस्माकम् अग्रिमः विषयः, अग्रिमं सूत्रं तुमुन् विधिरेव अनुवर्तते। तुमुन् विधि पुनः अग्रे अनुवर्तते। समानकर्तृकेषु तुमुन् इति अग्रिमः नियमः। समानकर्तृकेषु तुमुन् इति सूत्रम्। समानकर्तृकेषु तुमुन् इति तत्र सूत्रमस्ति। सूत्रस्य विवरणं वयं पश्यामः, तदनन्तरं तस्य उदाहरणानि पश्यामः। एकक्षणम् अत्र पश्यामः। प्रथमं सूत्रं, सूत्रसंख्या पश्यतु, समानकर्तृकेषु तुमुन्। तर्हि एकं तु इदानीं भविष्यदर्थे वयं दृष्टवन्तः। भविष्यदर्थे क्रियायाम् इति तुमुन्वलौ क्रियार्थायाम् इति एकेन सूत्रेण वयं तत् पठितवन्तः। एकप्रकारः तुमुन् प्रत्ययस्य। इदानीम् अपरस्मिन् अर्थे समानकर्तृकेषु तुमुन् इति अग्रिमं सूत्रम्। समानकर्तृकेषु तुमुन्। समानकर्तृकेषु इत्यस्य कः अर्थः? समानः कर्ता येषां ते इति समानकर्तृकाः इति तस्य विग्रहवाक्यं। समानः कर्ता येषां ते इति समानकर्तृकाः तेषु समानकर्तृकेषु इति अस्ति। तेषु समानकर्तृकेषु इति तस्य विग्रहवाक्यं। बहुव्रीहिसमासः। समानकर्तृकेषु इति सप्तम्यन्तं पदं, तुमुन् इति प्रथमान्तं पदम् इति पदद्वयं। तत्र इच्छार्थेषु इति अनुवर्तते। इच्छार्थेषु इति पदं तत्र नास्ति। इच्छार्थेषु लिङ्लोटौ इति सूत्रम्। इच्छार्थेषु लिङ्लोटौ इति सूत्रं। तस्मात् सूत्रात् इच्छार्थेषु इति अनुवर्तते। अनन्तरं एतत् सूत्रं भवन्तः पूर्वमेव जानन्ति। कृततिङ् इति सूत्रं। कृततिङ् इति सूत्रात् कृत् इति अनुवर्तते। एते सर्वे अधिकाराः सन्ति। प्रत्ययः, परश्च, आद्युदात्तश्च, धातोः। धात्वधिकारे विषयः चलति, भवन्तः जानन्ति। अनन्तरं परः प्रत्ययः भवति इति सर्वं वयं जानीमः। तेन कारणेन तत्र अधिकविवरणस्य आवश्यकता नास्ति। तत्र एवमस्ति, इच्छार्थेषु धातुषु समानकर्तृकेषु उपपदेषु धातोः किं भवति? धातोः तत्र तुमुन् प्रत्ययः भवति इति तत्र विषयः। यदा इदानीं पूर्वं वयं क्रियार्थो उपपदम् इति विषयम् उक्तवन्तः। अर्थात् क्रियार्था क्रिया उपपदमस्ति चेत् इति तत्र वयम् उक्तवन्तः। इदानीम् अत्र
अक्रियार्थ उपपादनम अक्रियार्थ उपपदार्थम अक्रियार्थ उपपदार्थम एतत् इति तत्र विवरणम् अत्र अस्ति। पश्यतु, अत्र समानकर्तृकेषु तुमुन् इति सूत्रम्। अत्र प्रथमं वाक्यं पश्यतु, अक्रियार्थोपपदार्थम् एतत् इति। अर्थात् किमस्ति, पूर्वसूत्रे क्रियार्था क्रिया उपपदं भवति चेत् तुमुन् भवति इति आसीत्। पूर्वसूत्रस्य विवरणे किम् आसीत्, क्रियार्था क्रिया द्रष्टुं याति, द्रष्टुं याति, तत्र याति इति क्रियार्था क्रिया अस्ति। व्रजति, कृष्णं द्रष्टुं व्रजति, तत्रापि व्रजति इति क्रिया अस्ति, तद् द्रष्टुम् इति दर्शनक्रिया निमित्तं व्रजनक्रिया इति आसीत्, इत्युक्ते क्रियार्था क्रिया आसीत्। अत्र तथा नास्ति। अत्र क्रियार्था क्रिया उपपदे भवति तुमुन् भवति इति पूर्वमुक्तमस्ति, तद् अत्र नास्ति। अत्र प्रकृतसूत्रे क्रियार्था क्रिया क्रियार्थां क्रियां विना अपि क्रियार्था क्रियायाः अपेक्षा नास्ति, क्रिया विना क्रियार्था क्रिया तत्र किं भवति, इच्छार्थक क्रियामात्रे उपपदे, केवलम् इच्छार्थक क्रिया, इच्छार्थक क्रिया यत्र भवति तत्रैव समानकर्तृकेषु इच्छार्थक क्रिया भवति। अहं किमपि इच्छामि, तर्हि यद् इच्छति तस्मात् तत्र तत्र इच्छार्थक क्रियायाम् उपपदे तुमुन् प्रत्ययः भवति, तत्र एककर्तृकः भवति। अर्थात् तत्र पूर्वक्रियायां तत्र कर्तृद्वय तत्र एतदस्ति खलु, व्रजति पश्यति इति, तत्र कर्तृशक्तिद्वयमस्ति, कर्तृशक्तिद्वयमस्ति तत्र। अत्र तथा नास्ति, अत्र केवलम् इच्छार्थक एककर्तृशक्तिः अस्ति। एककर्ता कर्तृक धातोः धातु उपपदे तत्र किं भवति, धातोः तुमुन् प्रत्ययः भवति इति। इच्छार्थकेषु एककर्तृकेषु उपपदेषु धातोः तुमुन् स्यात्। पूर्वोक्त उदाहरणे तत्र कर्तृशक्तिद्वयं तत्र आसीत्। यदा वयं स्मरामः, यदा एकवारम् अत्र पश्यतु भवन्तः, तत्र पश्यतु, अत्र पश्यतु, गोपी इच्छति वेणुवादनं शृणोति, गोपी इच्छति वेणुवादनं शृणोति इत्यत्र कर्तृशक्तिद्वयमस्ति। अत्र वेणुवादनं शृणोति इति वेणुवादनं श्रोतुं गच्छति इति, गच्छति इति क्रियार्था क्रिया, परन्तु इच्छति इति क्रियार्था क्रिया नास्ति। इच्छति इति क्रियार्थक्रिया इति न भवति, तत्र एव कर्तृशक्तिद्वयं न भवति। तर्हि तत्र यदा यदा उदाहरणाय भोक्तुम् इच्छति, भोक्तुम् इच्छति, तत्र तु कथं नास्ति, तत्र इच्छति इति क्रियार्था क्रिया नास्ति। सर्वाः क्रियाः क्रियार्था क्रियाः न भवितुमर्हन्ति, इच्छति इति क्रियार्था क्रिया नास्ति। तर्हि तत्र एककर्तृशक्तिः अस्ति, तत्र इच्छति इत्यस्य तत्र कर्तृशक्तिद्वयं नास्ति। यदा अत्र कर्तृशक्तिद्वयं, गोपी इच्छति वेणुवादनं शृणोति, तथा अत्र नास्ति। अत्रापि पश्यतु, भक्तः काशीं गच्छति, भक्तः गङ्गायां स्नाति, अत्रापि एवमस्ति, स्नातुं काशीं गच्छति इति कर्तृशक्तिद्वयम्। अत्र तथा नास्ति। तर्हि तादृशसन्दर्भे तत्र किं भवति, इच्छार्थकधातूनां प्रयोगे एककर्तृकेषु उपपदेषु तत्र किं भवति, धातोः तुमुन् स्यात्, धातोः तुमुन् प्रत्ययः भवति इति तस्य आशयः। इच्छार्थेषु धातुषु समानकर्तृकेषु उपपदेषु धातोः तुमुन् प्रत्ययः भवति। तत्र तुमुन् प्रकृत्यपेक्षम् एव समानकर्तृत्वं कर्तृत्वम् इति। तत्र तुमुन् इत्यस्य प्रकृतिः अस्ति, तदपेक्षा अस्ति। तत्र इच्छति भोक्तुम्, इच्छति भोक्तुम् इत्यस्य किमस्ति, कामयते भोक्तुम् इत्यर्थः। इच्छति भोक्तुम् इत्युक्ते कामयति भोक्तुं, तत् इच्छार्थक सर्वेषां सर्व इच्छार्थकमस्ति, इच्छार्थकमस्ति इति कृत्वा तत्र सर्वेषु इच्छार्थकशब्देषु अर्थ मर्यादा अस्ति, शब्दमर्यादा नास्ति। तत्र कामयति इत्यपि प्रयोगः भवति, वाञ्छति इत्यपि प्रयोगः भवति, वष्टि इत्यपि प्रयोगः भवति, कोऽपि वा इच्छत्यर्थक सर्वेषां धातूनां प्रयोगे।
अत्र शब्दमर्यादा अस्ति, अर्थमर्यादा अस्ति, शब्दमर्यादा नास्ति। तर्हि तत्र एवं प्रयोगः भवति। तर्हि उदाहरणाय तत्र वयं दृष्टवन्तः किमस्ति उदाहरणं पश्यतु। इच्छति भोक्तुम् इति उदाहरणम्। इच्छति भोक्तुम् इति तत्र उदाहरणमस्ति। अर्थात् तत्र तस्य आशयः तु स्पष्टः। यदा यः भोजनं कर्तुम् इच्छति इत्यर्थे भोक्तुम् इच्छति इति अस्ति। अत्र भुज धातुः अस्ति। तत्र प्रक्रिया अपि द्रष्टव्या अस्ति अस्माभिः। भुज धातुः अस्ति। भुज धातोः तुमुन् प्रत्ययः भवति। तर्हि कथं भवति? भुज धातोः अर्थं भवन्तः जानन्ति इति मन्ये। भुज धातोः अर्थः कः अस्ति? भुज धातु भुनक्ति इति भवति खलु। अहं बुद्ध्या एव धातुपरिचयम् अपि अत्र करिष्यामि। भवन्तः किञ्चित् भवतामपि अभ्यासः भवति इति अहम् इच्छामि। पश्यामः। इदानीं पश्यतु अत्र भुज पालन अभ्यवहारयोः इति धातुः अस्ति। पश्यतु पूर्णधातोः परिचयः एवमस्ति। तत्र भुज धातु पालन अभ्यवहारयोः इति धातोः अर्थः तत्र एवं भुनक्ति इत्यादि रूपाणि भवन्ति। तत्र एवं अन्यरूपाणि अपि दत्तानि सन्ति। भवन्तः एतद् सर्वदा पश्यन्तु इति मम कथनं। कारणम् एतेन यदा कदाचित् समयः भवति भवन्तः धातुपाठस्य अध्ययनं कुर्वन्तु। तर्हि भिन्नभिन्नप्रयोगाणि अपि पश्यतु। अत्र भावकर्मणि एवं प्रयोगः भवति। तत्र भावार्थे भुज्यते भुज्यते भुज्यन्ते। यदा इदानीम् अत्र भावकर्मणपर्यन्तं दत्तमस्ति। अनन्तरम् अग्रे अपि एतस्य अपडेशन्स् भवन्ति। तदा भवन्तः सन्नन्तानामपि सर्वं द्रष्टुं शक्नुवन्ति। तर्हि अत्र भुनक्ति इति अस्ति। एतद् रूपमस्ति। भुज धातुः अस्ति। भुज धातोः तत्र वयम् इदानीं तस्य भोक्तुम् इति भवति। तस्य प्रक्रिया भवति। तद्वयं पश्यामः इदानीं। तत्र एकमेव उदाहरणम् अहं स्वीकरोमि। अन्यत् केवलं मौखिकं वदामि, दर्शयामि। इदानीं किमस्ति? भुज धातु, रैट्। भुज धातु तुमुन्नस्ति चेदपि वयं जानीमः अनुबन्धलोपानन्तरं तुम् इति अवशिष्यते, रैट्। तुमुन् इति वयं जानीमः। तुमुन् इत्यत्र नकारस्य लोपः भवति, उकारस्य लोपः भवति। तर्हि तत्र भुज इति भवति। भुज तुम् इति भवति। वयं जानीमः आर्धधातुकलकारः अयं। सार्वधातुक आर्धधातुकलकारः अयम्। आर्धधातुकलकारः अस्ति इति कृत्वा तत्र किं भवति? पुगन्धलघूपथस्य इति नियमः। तदाधारेण लघूपथा अस्ति अत्र। भुज इति ह्रस्व उकारः, उपधायां ह्रस्व उकारः, तस्य गुणः भवति। तर्हि किं भवति? भो इति भवति। भोज अनन्तरं तुम् इति भवति। भोज तुम् इति भवति। वयं जानीमः भोज तुम् इति भवति चेत् तत्र किं भवति? जकारस्य स्थाने तत्र चवर्गस्य स्थाने कवर्गः भवति। तर्हि चोः कुः इति सूत्रं। तत् सूत्रं भवन्तः जानन्ति बहवः। ये न जानन्ति ते एकवारं पश्यन्तु। एतत् सर्वप्रथमम् एकवारमेव दर्शयामि, सर्वदा न दर्शयितुं शक्नोमि। एकवारं वदामि। चोः कुः चवर्गस्य स्थाने कवर्गादेशः भवति। चवर्गीयवर्णस्य पदान्ते झलिपरे कवर्गादेशः भवति इति चोः कुः इति सूत्रं। तेन किं भवति? अत्र तेन जकारस्य स्थाने कवर्गः भवति। इत्युक्ते किं भवति? कः वर्णः भवति? भोग अनन्तरं तुम् इति भवति। भोग तुम् इति भवति। तदनन्तरं पुनः गकारस्य स्थाने खरिचा इति सन्धिनियमः वयं जानीमः। खरिचा इति सूत्रेण तत्र ककारादेशः भवति। तर्हि चर्त्वं भवति। तर्हि भोग तुम् मिलित्वा तत्र भोक्तुम् इति रूपसिद्धिः भवति। इति भोक्तुम् इति तस्य प्रक्रिया एवमस्ति। भोक्तुम् इत्यस्य प्रक्रिया एवम्। भवन्तः प्रक्रियां ज्ञातवन्तः। भोक्तुम् इति अस्ति, प्रातिपदिकमस्ति। तत्र कृत्तद्धितसमासः इति सूत्रेण तत्र प्रातिपदिकसंज्ञा भवति।
सुप्रत्ययः भवितुं केवलं ह्यः कोऽपि नासीत् अद्य नवीनतया कोऽपि अस्ति चेत् अहं वदामि अत्र भोक्तुं सुप्रत्ययः भवति प्रथमा एकवचने परन्तु कृन्मेजन्तः इति नियमः कृन्मेजन्तः इति नियमेन मान्तम् अव्ययं भवति एतत् अर्थात् यत् मकारान्त कृत्प्रत्ययान्तः कृत्प्रत्ययान्तस्य शब्दस्य अव्ययसंज्ञा भवति अव्ययसंज्ञा भवति चेत् अव्ययादाप्सुपः इति सूत्रेण विभक्तिप्रत्ययस्य लोपः भवति लोपः भवति चेत् तत्र केवलम् एतदेव अवशिष्येत भोक्तुम् इति अव्ययमस्ति तेन अव्ययस्य समानं त्रिषु लिङ्गेषु इति अस्ति तर्हि सर्वासु च विभक्तिषु सर्वेषु च वचनेषु यन्नव्ययति तदव्ययम् इति वयं जानीमः तस्य आधारेण अत्र किं भवति भोक्तुम् इति तत्र अव्ययशब्दः इति ह्यः प्रतिपादितः मया परन्तु अद्य कोऽपि अन्यः कोऽपि अस्ति तर्हि तेषां कृते अहम् एतत् प्रतिपादितवान् एतावदेव तस्मिन् विषये वक्तव्यमस्ति एवं तत्र अन्ये शब्दाः अपि द्रष्टव्याः केवलम् एतादृश उदाहरणानि अन्यापि इच्छत्यर्थकशब्दानां तत्र योगे एवमेवं भवति इति अन्ये शब्दाः अपि तत्र भवन्ति उदाहरणाय तत्र तस्मिन्नेव प्रकरणे तस्मिन्नेव सन्दर्भे तत्र उदाहरणं दत्तं भवतां कौमुदी पुस्तके वष्टि भोक्तुम् इति वष्टि भोक्तुम् इति अस्ति वष्टि इति शब्दः अस्ति वष्टि इति शब्दः कस्मिन् अर्थे भवति वष्टि इति इच्छति इत्यर्थः वष्टि इत्युक्ते इच्छति इत्यर्थः कस्मात् धातोः निष्पन्नः शब्दः अस्ति सः वश वशधातु वशधातु अस्ति वशकान्तौ वशकान्तौ इति तत्र अस्ति पश्यतु भवन्तः कदाचित् अयम् एकः नवीनः शब्दः नवीनः धातु वशकान्तौ इति अस्ति इच्छार्थे अस्ति वशकान्तौ इति तत्र तस्य एवं सिद्धरूपमस्ति वष्टि उष्टः उशन्ति वक्षि उष्टः उष्ट वश्मि उष्टः उष्वः उष्मः इति तत्र अदादिप्रकरणे अस्ति सकर्मकधातु सेट् अस्ति तत्र वष्टि इति एतद् वाश उषतुः उषुः इत्यादि रूपाणि भवन्ति तस्य लिट् लकारे एवं वष्टि इति इच्छति इत्यर्थः इच्छति इत्यर्थः तर्हि तदेव अत्र दत्तमस्ति तत्र पश्यतु वष्टि भोक्तुम् इति एकं वाक्यं वाञ्छति भोक्तुम् इति अपरं वाक्यं वाञ्छति भोक्तुम् इति अपरं नाम प्रश्नान् यदि कोऽपि प्रश्नः अस्ति भवताम् अत्र कोऽपि अत्र चाट् बाक्स् मध्ये लिखितमस्ति भवतां प्रश्नानां कृते अहम् एकं सूचनां दातुम् इच्छामि अस्माकं तदर्थमेव वाट्सप् मध्ये अस्माकं कश्चन गणः निर्मितः अस्ति तत्र भवन्तः प्रश्नान् प्रष्टुं शक्नुवन्ति तस्य उत्तरम् अहं वा अन्यः कोऽपि यः जानाति यः प्रथमं पश्यति सः तस्य उत्तरं ददाति तत्र इदानीं नीरजः कमपि प्रश्नं पृष्टवान् अत्र एप इति किमस्ति इति अहं न ज्ञातवान् भवान् कुतः तद् प्रश्नं पृष्टवान् इति यदा अहम् इदानीं अस्मिन् सन्दर्भे कुत्र एप इति अहं न दृष्टवान् भवान् वदति चेत् अहम् उत्तरं वक्तुं प्रयत्नं करिष्यामि इदानीम् अन्यथा भवान् गणे पृच्छतु वाट्सप् गणे तत्र अहम् उत्तरं वदामि अत्र पृष्टुमर्हति भवतां प्रश्नः मया न अवगतः अस्तु अग्रे गच्छामः तत्र एवमस्ति वष्टि अनन्तरं वाञ्छति इति अस्ति वष्टि अनन्तरं वाञ्छति इति अस्ति तर्हि वाञ्छति भोक्तुम् इति तत्र समानं तद् वाञ्छति इत्यपि समानं तत्र केवलं कौतुकाय वयं पश्यामः अत्र कानिचन एतत् कदाचित् मया कृत्वा स्थापित स्लैड्स् सन्ति भवतां केवलं पश्यतु एवमेव वाक्यानि भवन्ति यदि समानः कर्ता तथा इच्छार्थकधातूनां प्रयोगे एवं भवति यदा उदाहरणं वाक्यरूपेण देवदत्तः भोक्तुम् इच्छति देवदत्तः पठितुं वाञ्छति देवदत्तः वक्तुं कामयते एतत् सर्वत्र इच्छति वाञ्छति
कामयते इति सर्वमपि तत्र इच्छार्थकधातवः, तस्मात् एवं प्रयोगः भवति। रैट्, इदानीं भवन्तः ज्ञातवन्तः इति मन्ये। एतत् पुनः अनन्तरं पश्यामः। इदानीं वयम् अग्रिमसूत्रं प्रति गच्छामः। तर्हि समानकर्तृकेषु तुमुन् इति सूत्रस्य विवरणम् अत्र समाप्तम्। इतोपि कुत्र तुमुन् भवति इति कुत्र किञ्चित् विशेषः अस्ति, तत्र वयं सूत्रं पश्यामः। तत्र पश्यतु सूत्रम्। इदानीं एतत् सूत्रमस्ति। तत्र सूत्रम् एतदस्ति। अहम् अत्र एतत् प्ले करोति चेत् भवन्तः शकधृषज्ञाग्लाघटरभलभक्रमसहार्हास्त्यर्थेषु तुमुन्। भवन्तः श्रोतुं शक्नुवन्ति वा? एतद् उच्चारणम् अत्र यदस्ति तदेव अहं न जानामि। शकधृषज्ञाग्लाघटरभलभक्रमसहार्हास्त्यर्थेषु तुमुन्। तत्र सर्वे धातवः मिलित्वा स्थापितम् इति कृत्वा तत्र पठितुं किञ्चित् कष्टं भवति, तावदेव। शक दृश ज्ञा ग्ला घट रभ लभ क्राम क्रम सह अर्ह अस्त्यर्थेषु तुमुन् इति सूत्रम्। शक दृश ज्ञा ग्ला घट रभ लभ क्रम सहार्हास्त्यर्थेषु तुमुन् इति सूत्रमस्ति। धातवः सन्ति सर्वे। शक दृश ज्ञा ग्ला घट रभ लभ क्रम सह अर्ह अस्त्यर्थकधातवः इति। अस्त्यर्थेषु इति द्वन्द्वान्ते श्रूयमाणं शब्दं तत्र प्रत्येकम् अभिसम्बध्यते इति नियमः अस्ति, परन्तु अत्र तथा नास्ति। अत्र विग्रहवाक्यं किञ्चित् विशेषतया करणीयमस्ति। अत्र प्रथमं तु अस्ति अर्थः येषां ते इति अस्त्यर्थाः इति एकः शब्दः। तत्र एवं नास्ति, यदा प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति मात्राशब्दस्य प्रत्येकं योगः इव अर्थशब्दस्य प्रत्येकं योगः नास्ति। अत्र अस्ति अर्थः येषां ते इति अस्त्यर्थः इति अस्त्यर्थाः इति बहुव्रीहिसमासः। तदनन्तरं पुनः अग्रे भवति। अत्र तत्र एवमस्ति, शक दृश ज्ञा ग्ला रभ लभ क्रम सह अर्ह इति धातवः। तत्र किमस्ति? शकश्च दृशश्च ज्ञाच ग्लाच घटश्च रभश्च लभश्च क्रमश्च सहश्च अर्हश्च किं भवति? अस्त्यर्थाश्च इति अभियोजनीयम्। अस्त्यर्थाश्च इति इतरेतरयोगद्वन्द्वः। तर्हि प्रथमम् अस्माभिः विग्रहवाक्यं करणीयम् अस्त्यर्थः इत्यस्य। अन्यथा तत् किं भवति? यदि अर्थशब्दस्य अन्ते स्थापयति चेत् द्वन्द्वान्ते श्रूयमाणः शब्दः प्रत्येकम् अपि सम्पद्यते इति नियमानुसारं शकार्थकधातूनां पर्यायाणां, दृशार्थकधातूनां तस्य पर्यायाणां इति अर्थः भवति। तथा अर्थः अत्र नास्ति। शक इति शक एव, तत्र शब्दमर्यादा अस्ति। तत्र केवलं शकधातुविषयः, दृशधातुविषयः, ज्ञाधातुविषयः, ग्लाधातुविषयः इति एव भवति। तत्र तु किं नास्ति? तेषां पर्यायशब्दानाम् अत्र स्वीकारः नास्ति। अत्र केवलम् अस्ति अस्त्यर्थानां धातूनां प्रयोगः, अस्त्यर्थानां धातूनाम् इति तत्र अस्ति। तत्र तर्हि अस्ति इति अर्थः येषां ते इति तत्र तस्य आशयः। तत्र विद्यते वर्तते इत्यादि अर्थाः भवन्ति खलु, ते सर्वे तत्र अन्तर्भवन्ति। तर्हि तेषां धातूनां प्रयोगे तत्र किं भवति इति येषु उपपदेषु, अर्थात् एते धातवः उपपदरूपेण यदि भवन्ति तर्हि तत्र तुमुन् भवति इति। तत्र समीपे उपपदरूपेण भवन्ति चेत् तस्य समीपे तत्र यः परधातुः भवति तस्मात् किं भवति? तस्मात् तुमुन् प्रत्ययः भवति इति तस्य आशयः। तर्हि अस्ति इति अर्थः येषां ते इति अस्त्यर्थाः। तदनन्तरं पुनः एतत् सर्वं
मिलित्वा शक शकश्च दृशश्च ज्ञाच ग्लाच जभश्च लभश्च क्रमश्च सहश्च अर्हश्च अस्त्यर्थाश्च इति इतरेतरयोगद्वन्द्वः सप्तमी बहुवचनं तेषु अर्थेषु इति सप्तमी बहुवचनं तुमुन् इति प्रथमा एकवचनं कृतति इति सूत्रात् कृत् इति अनुवर्तते प्रत्ययः परश्च आद्युदात्तश्च धातोः इति अधिकाराः तर्हि शकादिषु उपपदेषु अस्त्यर्थेषु वा धातुमात्रात् किं भवति तुमुन् प्रत्ययः भवति अत्रापि अक्रियार्थ उपपदार्थोऽयम् आरम्भः कारणम् अत्र पूर्वनियमः अस्ति खलु क्रियार्था क्रिया उपपदे इति अस्ति खलु क्रियार्थायां क्रियायाम् उपपदे इति सः नियमः अत्र नास्ति तस्मात् तत्र इदानीं वयं पश्यामः सूत्रार्थः स्पष्टः अर्थात् एतेषु उपपदेषु अर्थात् एते धातवः तस्य क्रियापदानि उपपदेषु तत्र किं भवति तुमुन् प्रत्ययः भवति इति उक्तं तत्र क्रियार्था क्रिया इति विषयः नास्ति क्रियार्था क्रिया इति विषयः अत्र नास्ति तर्हि तत्र एकैकम् उदाहरणं वयं पश्यामः तत्र एवमस्ति तत्र शक्नोति भोक्तुम् इति अस्ति शक्नोति भोक्तुम् इति तत्र उक्तमस्ति तत्र एवं तृष्णोति इत्यादौ अर्थग्रहणम् एतदेव मया प्रतिपादितम् अर्थग्रहणम् अस्तिनैव सम्बध्यते अर्थात् अर्थग्रहणम् अस्ति इत्यनेनैव सम्बध्यते इति अस्ति तत्र शकदृशज्ञा इति सूत्रमपि अक्रियोपपदार्थं शक्नोति भोक्तुमिति इति अत्र शक्तेः भोजनोद्देश्यत्वाभावेऽपि तुमुन् तत्र एवमस्ति तृष्णोति जानाति प्लायति घटते आरभते लभते क्रमते उत्सहते अर्हति वा भोक्तुम् इत्युदाहार्यम् एते शब्दाः मनोरमायां तस्य धातोः रूपाणि दत्तानि टेक्स्ट् मध्ये नास्ति मनोरमायाम् अस्ति तत्र यदा तत्र कः शब्दः शक इत्यस्य शक्नोति शकधातु तदहं दर्शयामि धातूनां परिचयम् अहं कारयिष्यामि तर्हि एतदस्ति अनन्तरत्वात् इति उक्तं तत्र अस्ति अर्थ इति तयोः अनन्तरत्वम् अन्तरत्वं नास्ति समीपमस्ति अस्ति अर्थः इति तत्र तेन कारणेन अस्ति भवति विद्यते वा भोक्तुम् इति तत्र एवं तत्र तस्य अर्थः अन्य इतर पर्यायशब्दाः तत्र स्वीकृताः सन्ति तर्हि तत्र भोक्तुम् इच्छति इति अस्ति प्रथमम् अस्ति भोक्तुम् इच्छति तर्हि एवमेवम् अन्येषां धातूनामपि तत्र प्रयोगः करणीयः शकधातु शक्नोति अत्र प्रक्रिया विषयः नास्ति कारणं भोक्तुम् इत्येव तत्र उदाहरणमस्ति तत्र भोक्तुम् इत्येव तत्र एतदस्ति केवलं धातूनां परिचयं करिष्यामि केचन धातवः नवीनाः अपि तत्र दृश्यन्ते यदा एकवारं वयम् अभ्यासं कुर्मः तर्हि तेन लाभः भवति इति कृत्वा यदा शकधातु भवन्तः जानन्ति शक इति धातुः अस्ति शकधातोः अर्थः तत्र एवमस्ति शकशक्तौ शक्ल इति धातु केवलं धातुपरिचयं करोमि शक्नोति इति अस्ति द्वितीयधातुः किमस्ति तत्र द्वितीयधातु दृश्यधातुः अस्ति राइट दृश्यधातुः अस्ति पश्यामः वयं यदा किं दृश्यधातोः किमस्ति दृश्यधातु तत्र कस्मिन् तत्र धृष्णोति भोक्तुम् इति अस्ति धृष्णोति भोक्तुम् इति तत्र एकं वाक्यं तत्र एकक्षणम् एतदस्ति तत्र एतदस्ति धातु पश्यतु मूलधातुः अस्ति ञिधृषा प्रागल्भ्ये इति धातुः अस्ति अत्र ञिधृषा प्रागल्भ्ये एतत् सर्वम् अस्माभिः स्मर्तव्यं बहूनां धातूनां परिचयः करणीयः धातूनां रक्षणमपि अस्माकं कार्यमस्ति कारणम् अन्यथा वयं प्रयोगमेव न कुर्मः चेत् एतेषां धातूनां कालान्तरे प्रयोगः एव न भवति तस्मात् एतद् अस्माकं सर्वेषां दायित्वं नवीनानां धातूनां तत्र यदस्ति यदा अज्ञातपूर्वाणां धातूनां विषये अपि अस्माभिः चिन्तनं करणीयम् इति तदर्थमेव अहम् एतत् दर्शयन् अस्मि तदनन्तरं तृतीयं किमस्ति
तृतीय धातुः कः अस्ति? ज्ञा धातुः अस्ति। ज्ञा धातु भवन्तः जानन्ति। ज्ञा धातु अवबोधने इति धातुः अस्ति। तर्हि तत्र किं वाक्यं करणीयमस्ति? जानाति भोक्तुम् इति वाक्यं भवति। जानाति भोक्तुम् इति क्रियादिगणः परस्मैपदी जानाति भोक्तुम्। तदनन्तरं ग्लै, ग्लै कस्मिन् अर्थे ग्लै अस्ति? ग्लै हर्षक्षये। ग्लै इति भवति धातु। ग्लै इति धातु ग्लै धातु ग्लै हर्षक्षये इति धातु अस्ति। तत्र कथं प्रयोगः भवति? ग्लै इत्यस्य धातोः कथं प्रयोगः अस्ति? तत्र ग्लायते इति प्रयोगः भवति। ग्लायते इति अस्ति। ग्लायति इति प्रयोगः भवति। अत्र भवतां पुरतः इदानीम् एकं स्लैड् दर्शयामि। तत्र एतत् सर्वं दृश्यते। तत्र पश्यन्तु। तत्र शक्नोति, भोक्तुं जानाति, अनन्तरं भोक्तुं ग्लायति, अनन्तरं रभ धातोः आ उपसर्गपूर्वकः भवति सर्वदा। आरभते, लभते, क्रमते, उत्सहते, अर्हति, अस्ति इति तत्र एतानि उदाहरणानि तत्र दत्तानि सन्ति। एतत् तस्य विवरणमस्ति। तत्र वयं दृष्टवन्तः। इदानीं पुनः अन्येषां धातूनां यदि भवन्तः इच्छन्ति अहं वदामि, अन्यथा वयम् अग्रे गच्छामः। तत्र तत्र किमस्ति? घटयति इति अस्ति। घटयति इति अस्ति। घातयति इति अभवत्, क्षम्यताम्। घटयति इति अस्ति। घटय, घटचेष्टायाम् इति अस्ति। तत्र घटयति इति रूपं भवति। एतत् घटचेष्टायाम् इति धातु, तस्मादेवं रूपं भवति। अग्रिममस्ति पुनः रभ धातु। तदहम् उक्तवान्। रभ, आरभते इति भवति। तत्र आत्मनेपदी भवति। आरभते, घटते, आरभते, आरभते वयं पश्यामः। आरभते इति पश्यतु। अत्र रभते इति भवति। पश्यतु, रभ धातु आत्मनेपदी। तत्र आ उपसर्गः अस्ति। तेन कारणेन आरभते इति अस्ति। आरभते इति रभ धातुः अस्ति। रभराभस्ये इति धातोः अर्थः। तत्र रभते इति एवमस्ति। तदनन्तरं पुनः अस्ति लभते। भवन्तः जानन्ति। क्रमते इत्यपि जानन्ति। क्रम पाद प्रक्षेपणे इति वा तथा अस्ति। क्रमते इति एवमस्ति। क्रमधातु पादविक्षेपे इति। क्रमधातोः पादविक्षेपे इति अस्ति। क्रामति इति रूपं भवति। तत्र पुनः एवम् अन्यानि उदाहरणानि अपि तत्र सहते, अर्हति इत्यादि उदाहरणानि द्रष्टव्यानि। एतावदेव तस्य विवरणं कृत्वा वयं पुनः अग्रे गच्छामः। अग्रिमं सूत्रमस्ति पर्याप्तिवचनेषु अलमर्थेषु इति अग्रिमं सूत्रम्। 3178 एतत् सूत्रमस्ति। अस्मिन् प्रकरणे, तुमुन् प्रकरणे अग्रिमं सूत्रं। तत्रापि अस्मिन् प्रकरणे अत्रापि एतदेव अस्ति। तुमुन् प्रत्ययः एव विषयः। तुमुन् प्रत्ययः एव अत्रापि विषयः। पर्याप्तिवचनेषु अलम् अर्थेषु इति पदच्छेदः। पर्याप्तिवचनेषु अलमर्थेषु इति द्विपदं सूत्रम्। पर्याप्तिवचनेषु अलमर्थेषु इति द्विपदं सूत्रं। विग्रहवाक्यं पश्यामः। पर्याप्तिः उच्यते यैः ते। पर्याप्तिः उच्यते यैः ते इति पर्याप्तिवचनाः। तेषु इति पर्याप्तिवचनेषु इति अस्ति। तेषु इति पर्याप्तिवचनेषु। तदनन्तरम् अलम् अर्थः येषां ते। अलम् अर्थः येषां ते
इति अलमर्थाः तेषु इति अलमर्थेषु इति सप्तमी बहुवचनं। तर्हि उभयमपि पदद्वयमपि सप्तमी बहुवचने अस्ति। पर्याप्तिवचनेषु अलमर्थेषु तुमुन् इति अनुवर्तते। तुमुन् इति वयम् अत्र अनुवर्तनं कुर्मः पूर्वसूत्रात्। तदनन्तरं पुनः कृत् इति अत्र अनुवर्तते। कृततिङ् इति सूत्रं यथा पूर्वं तत्र प्रत्ययः परश्च आद्युदात्तश्च धातोः इत्यादि तत्र अधिकारः भवति। अधिकारशब्दाः अपि तत्र भवति। तर्हि सूत्रे पदद्वयं द्विपदं सूत्रमिदं पर्याप्तिवचनेषु अलमर्थेषु इति तत्र तत्र द्विपदं सूत्रम् एतत्। तत्रापि तुमुन् प्रत्ययः एव विधीयते, तुमुन्नेव विषयः अस्ति। तर्हि कस्मात् तुमुन् विधीयते इति चेत् तत्र अलमर्थेषु, अलमर्थेषु इत्युक्ते एतदेतस्य कृते समर्थम् इति सामर्थ्यार्थेषु। अलमर्थेषु इत्युक्ते सामर्थ्यम् अर्थः यत्र भवति तत्र अलमर्थेषु इति। अर्थात् प्रवीणः कुशलः इत्यादि अर्थः भवति खलु, तदेव सर्वं सामर्थ्यं दर्शयति खलु। अयम् अस्मिन् अर्थे पर्याप्तः, अयम् अस्मिन् तत् पर्याप्त्यर्थक अर्थात् अलमर्श सामर्थ्यार्थे वर्तमान परिपूर्णता शब्दः इत्युक्ते पर्याप्त्यर्थः इत्युक्ते परिपूर्णतार्थः। पर्याप्तिवचनं, पर्याप्तिवचनं नाम पर्याप्तिः उच्यते यैः, अर्थात् एषः एतस्य कृते समर्थः इत्यादि यदा भावः भवति खलु, तस्मिन् सन्दर्भे यदा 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 प्रवीणः कुशलः पटुः इत्यादि, तदेव पर्याप्तः इत्युक्ते पर्याप्तः भोक्तुं, प्रवीणः भोक्तुं, कुशलः भोक्तुम् अथवा पटुः भोक्तुं सः एतद् भोजनार्थं पर्याप्तमस्ति इति एकम्। अनन्तरं भोक्तुं केचन भोजनकलायां बहु कुशलाः भवन्ति, अर्थात् सम्यक् भोजनं कुर्वन्ति, बहु आनन्देन भोजनं कुर्वन्ति। कुशलाः इत्युक्ते मम कथनस्य आशयः बहु खादति इति नास्ति, व्यवस्थितं खादति इत्यर्थः। भोजनकुशलः इत्युक्ते भोजनकुशलः भोक्तुम् इत्युक्ते बहु खादति इति बहु प्रमाणेन खादति इति नास्ति, व्यवस्थितं खादति इत्यर्थः। यदा आवश्यकं क्रमशः क्रमशः भोजनस्य भोजनकला इति कापि कला अस्ति, तत् सर्वे न जानन्ति। सामान्यतः इदानीं सर्वे किं कुर्वन्ति, सर्वव्यञ्जनानि सर्वं ओदने किमपि स्थापयित्वा किमपि मिश्रणं कृत्वा किमपि स्थापयित्वा खादित्वा धावति। यदा विशेषतया विवाहसन्दर्भेषु अहं पश्यामि यत्र भोजनं तत्र चलति, तत्र गत्वा वयं पश्यामः चेत् भोजनं कर्तुं मनः एव न भवति। जनाः एकसप्ताहेन अनशनं कृत्वा भोजनार्थम् आगताः इव तत्र कोलाहलं कुर्वन्ति आगत्य भोजनकाले। तत्र एकसप्ताहेन ते भोजनमेव न दृष्टवन्तः इव। तर्हि तथा नास्ति, अत्र भोजने कुशलः इत्युक्ते भोक्तुं कुशलः इत्युक्ते सः तस्यां कलायां समर्थः, सम्यक् जानाति इत्यर्थः, व्यवस्थितं भोक्तुं जानाति इत्यर्थः। तर्हि तत्र पर्याप्तिः इति पूर्णता अत्र सूत्रे विवरणं दत्तमस्ति। केनापि कारणेन अग्रे का सूत्रसङ्ख्या अस्ति वो किञ्चित् अग्रे गतं हस्तम् अनवधानेन 3-1 चलति खलु, 317 क्षम्यताम्। एकक्षणं तत्र किञ्चित् वक्तव्यमासीत्। 317 ओके। तर्हि तत्र वाक्यमस्ति पर्याप्तिः पूर्णता इति अस्ति। पर्याप्तिः पूर्णता, पर्याप्ति इति सूत्रे यः शब्दः दत्तः तस्य अर्थः सिद्धान्तकौमुद्यां दत्तमस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। अनवधानेन एतस्य पेज् नम्बर् किञ्चित् सिम्रन् वदतु, तर्हि अहं शीघ्रं तत्र गन्तुं शक्नोमि। PDF मध्ये भवती स्मरति वा? एकक्षणं वदामि।
अस्तु आगतम् आगतम् हा 3-1 मम अनवधानेन कथञ्चित् उक्त्वा मम हस्तं रैट् आगतम् पर्याप्तं पर्याप्तिः इति पूर्णता एतद् दर्शयितुमेव अहम् एतद् अन्वेषणं कृतवान् पर्याप्तिः इत्यस्य अर्थः पूर्णता इति तद्वाचिषु सामर्थ्यवचनेषु उपपदेषु तुमुन् स्यात् इति सूत्रार्थः एतद् दर्शयितुमेव मम प्रयासः आसीत् तद्वाचिषु इत्युक्ते पर्याप्त्यर्थक सामर्थ्यवचनेषु इति पर्याप्त्यर्थं सूचयति तादृश सामर्थ्यार्थकशब्दः अर्थात् तत्र सामर्थ्यार्थकशब्दः भवति परन्तु सः कस्मिन् अर्थे तत्र पूर्णतार्थं पर्याप्त्यर्थं यदा द्योतयति यदा उदाहरणाय तत्र पश्यतु पर्याप्तः भोक्तुम् इत्युक्ते तत्र भोक्तुं पर्याप्तः इत्युक्ते तत्र सामर्थ्यं दर्शयति पूर्णतां दर्शयति अनन्तरं कुशलः प्रवीणः इत्यादिषु तत्र पूर्णतां दर्शयति पर्याप्तः भोक्तुं प्रवीणः भोक्तुं कुशलः भोक्तुम् अनन्तरं पटुः इत्यादि तत्र एवं तत्र प्रयोगः भवति तर्हि वाक्यानि कथं भवन्ति इति भवन्तः दृष्टवन्तः अत्रापि कानिचन उदाहरणानि अत्र सन्ति एकक्षणं तावदेव अस्ति तर्हि अत्र वयं पश्यामः तर्हि पर्याप्त्यर्थवचनेषु इति उक्तं तत्र रैट् तर्हि तुमुन् स्यात् इति पर्याप्तः एतत् तावदेव वक्तव्यमस्ति अत्र एकं दलप्रयोजनमस्ति पर्याप्तिवचनेषु इति किमर्थम् इति एकः प्रश्नः अर्थात् तत्र सूत्रे पर्याप्तिवचनेषु अलमर्थेषु इति किमर्थम् इति प्रश्नः तर्हि तत्र उक्तमस्ति तत्र सर्वत्र अलम् इत्यस्य पर्याप्ति इत्यर्थः तथा न भवति यदा तुमुन्वधायक पर्याप्त्यर्थवचनमर्थेषु इत्यत्र पर्याप्तिवचनेषु इत्यस्य प्रयोजनमस्ति अलम् अर्थः भवति तदापि तत्र सर्वत्र अलम् इत्यस्य तत्र पर्याप्त्यर्थः भवतु इति नास्ति पर्याप्त्यर्थः सर्वत्र भवेत् इति नास्ति अलम् इत्यस्य भिन्नभिन्न अर्थाः भवन्ति तर्हि अलमर्थाः केवलं पर्याप्त्यर्थे इति नास्ति तस्मादेव तत्र विशेषतया आचार्यः पर्याप्त्यर्थक अलमर्थेषु इति उक्तवान् अन्यथा किं भवति अलम भुक्त्वा इति अस्ति प्रयोगः पश्यतु अलम भुक्त्वा इति अस्ति अलम भुक्त्वा इत्यत्र भिन्नः अर्थः तत्र निषेधः अर्थः अलम इत्यत्र तत्र निषेधः अर्थः तत्र अलम भुक्त्वा इति यदा भवता भुक्त्वेन तद् पर्याप्तं न भवति इति आशयः भवति यदा वयं श्रमेण साध्यं नास्ति इति वयं तत्र दृष्टवन्तः अलम महीपाल तव श्रमेण इति रघुवंशे अस्ति खलु अलम महीपाल तव श्रमेण साध्यं नास्ति इति तत्र अलम इति शब्दस्य पर्याप्त्यर्थः नास्ति तत्र तर्हि अलम इति शब्दस्य सर्वत्र पर्याप्त्यर्थः इति नास्ति तस्मात् अलम इत्यस्य यत्र पर्याप्त्यर्थः भवति तत्रैव अयं नियमः भवतु इति कृत्वा आचार्यः सूत्रे पर्याप्ति शब्दस्य ग्रहणं कृतवान् इति तस्य आशयः तेन अलम भुक्त्वा इति प्रत्युदाहरणं तत्र अस्ति तत्र अलम भुक्त्वा इत्यत्र पर्याप्तिवचनं नास्ति अलम भुक्त्वा इत्यत्र तस्मात् तत्र किमस्ति मत् खावो इति अर्थः मा भोजनं करोतु इत्यर्थः अलम भुक्त्वा इत्यत्र तस्मात् तुमुन् प्रत्ययः तत्र न भवति इति प्रत्युदाहरणं तत्र प्रत्युदाहरणम् अस्ति तर्हि तत्र एवं तेन अलम भुक्त्वा इति तस्य प्रत्युदाहरणम् अत्र पर्याप्त्यर्थकः नास्ति प्रयोगः तस्मात् अत्र तुमुन् प्रत्ययः नास्ति इत्यर्थः अलमर्थेषु किम् इति पुनः द्वितीयशब्दस्य प्रयोजनं पृच्छति अलमर्थेषु इति किमर्थम् इति द्वितीयस्य प्रश्नस्य अर्थः तस्य उत्तरमस्ति पर्याप्तं भुङ्क्ते इति तत्र अलम् इत्यस्य एकक्षणम् अहम् आगच्छामि एकक्षणं तिष्ठतु
तत्र पर्याप्त्यर्थक तत्र अस्ति, तत्र विषयः अलमर्थेषु किम् इति अस्ति। तर्हि तत्र प्रत्युदाहरणं पश्यतु, तत्र प्रत्युदाहरणमस्ति भुङ्क्ते इति। किं पर्याप्तं भुङ्क्ते इति प्रत्युदाहरणमस्ति। तर्हि तत्र कः अर्थः अस्ति तस्य? यदा पर्याप्त्यर्थवचनेषु इति तत्र पर्याप्त्यर्थवचनम् अस्ति, तदनन्तरमपि पुनः सामर्थ्यार्थमिति किमर्थम् इति प्रश्नः। तर्हि तस्य एवमस्ति, पर्याप्तं भुङ्क्ते इति तत्र किमस्ति, तत्र केवलं पर्याप्तार्थकशब्दानामपि न भवति। तत्र पर्याप्तं भुङ्क्ते इत्यत्र पर्याप्तार्थं तु अस्त्येव, परन्तु तत्र अलमर्थं, यदा सामर्थ्यम् इति अर्थः तत्र नास्ति। पर्याप्तं भुङ्क्ते इत्यत्र तत्र कः अर्थः नास्ति, सामर्थ्यम् इत्यर्थः तत्र नास्ति। पर्याप्तमिति अस्ति, पर्याप्तं भुङ्क्ते इति तत्र किम्, अत्र तेन पर्याप्तं भुङ्क्ते इत्यत्र किं दर्शयति इत्युक्ते, तत्पूर्वमहम् उक्तवान् खलु, अरे पर्याप्तम् इत्युक्ते तस्य आशयः कः, प्रभूतं खादति इति अर्थः नास्ति। तत् प्रथमवाक्ये किमस्ति, भोक्तुं पर्याप्तः भोक्तुम् इत्युक्ते तत्र भोक्तुं प्रवीणः इत्यर्थः, समर्थ्यं दर्शयति तत्र। परन्तु पर्याप्तं भुङ्क्ते इत्यस्य आशयः भिन्नः। पर्याप्तं भुङ्क्ते इत्यस्य आशयः अस्ति प्रभूतं खादति इत्यर्थः, अर्थात् एतावत् स्वीकृत्य उपविश्य सम्यक् खादति इति तस्य आशयः। तत्र अयं भावः नास्ति। पश्यतु, यदा तथापि तेन कारणेन भवता यदा प्रयोगसन्दर्भे एतदपि वक्तव्यं, यदा भवतः चिन्तयन्ति एषः सम्यक् खादति इत्यर्थे कमपि उद्दिश्य यदा अयं महोदयः पर्याप्तं भुङ्क्ते इति वदति चेत् निन्दा भवति। पर्याप्तं भुङ्क्ते इति वदति चेत् निन्दा भवति। किमर्थं निन्दा? एषः प्रभूतं खादति इत्यर्थः तस्य। भोक्तुं पर्याप्तः इति वदति चेत् एषः भोजने समर्थः, अर्थात् सम्यक् व्यवस्थितरीत्या एषः भोजनं करोति इत्यर्थः भवति। इति प्रयोगेण तुमुन् तत्र केवलं पश्यतु, अत्र प्रयोगे ईषन्मात्रभेदः अस्ति, परन्तु अर्थे महान् भेदः भवति। एकमुद्दिश्य देवदत्तः भोक्तुं पर्याप्तः इति वदति चेत् देवदत्तः व्यवस्थितरीत्या भोजनं करोति इत्यर्थः। देवदत्तः पर्याप्तं भुङ्क्ते इत्युक्ते देवदत्तः प्रभूतं भोजनं करोति इत्यर्थः गम्यते इति तस्य आशयः। इदानीं भवतः तस्य भावः भवद्भिः अवगतः स्यात् इति अहं पश्यामि। तर्हि प्रभूतेः गम्यते इति, न तु भोक्तुः सामर्थ्यम् इति तस्य आशयः। तदर्थमेव आचार्यः सूत्रे अलमर्थेषु इति पदस्य प्रयोगं कृतवान्। तेन प्रभूतता इह गम्यते। पश्यतु, अत्र पर्याप्तं भुङ्क्ते इत्यत्र प्रभूतता, बहु खादति इत्यर्थः तत्र भवति, न तु भोक्तुः सामर्थ्यं। भोक्तुः भोजनस्य सामर्थ्यं तत्र न दृश्यते, न लक्ष्यते इति तस्य आशयः। एतावदेव तस्य सूत्रस्य विवरणमस्ति। पर्याप्तिवचनेषु अलमर्थेषु पर्याप्तिः पूर्णता, तद्वाचिषु सामर्थ्यवचनेषु उपपदेषु तुमुन् स्यात्, पर्याप्तः भोक्तुं प्रवीणः कुशलः पटुरिति इति तस्य अर्थः एवं भवति। इदानीं कानिचन शब्दान् वयं पश्यामः एकक्षणं। यदा कानिचन रूपाणि वयं पश्यतु। एतद् भवतां केवलम् एकम् आकारान्तधातवः भवन्ति चेत् कथं रूपाणि भवन्ति इति पश्यन्तु भवन्तः। यदा सर्वमेवं रूपाणि भवन्ति। आकारान्तधातवः भवति चेत् पातुं, दातुं, धातुं, हातुं, ज्ञातुं, स्नातुम् इति रूपाणि भवन्ति। यदि इकारान्तधातुः भवति चेत् कथं भवति रूपम् इति पश्यतु। जि इति भवति चेत् जि धातु जि जये, जेतुं, श्री श्रयितुं, क्षि क्षेतुं, स्मि स्मेतुं, श्वि श्वयितुम् इति रूपाणि भवन्ति। यदि ईकारान्तधातुः भवति तर्हि टी इति तत्र पेतुं, शयितुं, क्रेतुं, डयितुं, भेतुं, रेतुं। एतत् बहु सरलम् इति किमपि नास्ति, पठनीयं भवति एतत् सर्वम्। उकारान्तधातवः श्रोतुं, दोतुं, श्रोतुं, सोतुं, यवितुं, होतुम्। उकारान्तधातवः पवितुं, भवितुं, सवितुं, धवितुं। ऋकारान्तधातवः कर्तुं,
स्मर्तुं सर्तुं भर्तुं ऋकारान्त धातवः तृ पृ कृ गृ इत्यादि तरितुं तत्र वैकल्पिकं रूपं भवति तरितुमपि तरीतुं परितुं परीतुं करितुं करीतुं गृ गरितुं गरीतुम् एजन्तधातवः तत्र ह्वे ह्वातुं दो दातुं गै गातुं ध्यै ध्यातुम् अकारः उपधायामस्ति तादृशधातूनां पच पक्तुं वच वक्तुं पत पतितुं पठ पठितुं वदतुम् एवम् एवम् इदानीम् अन्यत् इदानीम् अद्य एतावत् पर्याप्तम् इदानीं समयः अस्माकं जातः इदानीं वयम् अत्र श्वः इतोपि अधिकं श्वः प्रतिपादयामः शान्तिमन्त्रेण अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। धन्यवादः।